प्राणायाम व्याहृत्यारोम ओम सत्यं गोदावरी दक्षिणायने हेमंत ಋತುಮಾರ್ಗ ಶ್ರೀಮಾತೆ ಮಂಡಲಾಂ ರೇತ್ಯಾಂ ಜನ್ಮ ನಕ್ಷತ್ರ ಜನ್ಮ ರಾಶಿನಾಥಸ್ಯಾಂ ಅಸ್ಮಿತಾ ನಾಮ್ಯಾಂ ಜನ್ಮ ನಕ್ಷತ್ರ ಜನ್ಮ ರಾಶಿನಾಥಸ್ಯಾಂ ಕಾರುಣ್ಯಸ್ಯಾಂ ಮಮ उपादानक्षेत्र परमेश्वर प्रीत्यर्थम् अस्माकं साधुमानं केवलदेव्यां ये विद्याव्यायां धर्मा अर्थ कामा मोक्ष चतुर्विधा फलवशासिद्ध्यर्थम् अपमृत्युपीडा प्रियाधारा दीर्घायुष्यवृद्ध्यर्थम् उद्योगक्षेत्रे विद्याक्षेत्रे दिने दिने अभिवृद्ध्यर्थं समस्ता तन्मङ्गलावृद्ध्यर्थं समस्तज्ञाना पीडा प्रियार्थं महागणपति महागणपति प्रीत्यर्थं ನವಗ್ರಹ ದೋಷಗಳಿಗೆ ನಿವಾರಣೆ ಮಾಡುವ ಮತ್ತು ಕಾಲಿನ ನಿವಾರಣೆ ಮಾಡುವ ತಾಯಿ ಮಾಡಿದ ಪಾಪಗಳು ಈ ಜನ್ಮ ಮಾಡಿದ ಪಾಪಗಳು ಕ್ಷಮಿಸಿ ಕೃಪೆಯನ್ನು ಕರುಣೆಯನ್ನು ಸಿದ್ಧಿ ಇಡೀ ತದಾದೋ ನಿರ್ವಿಘ್ನರಾ ಸಿದ್ಧ್ಯರ್ಥೇನ ಮಹಾಗಣಪತಿ ಪ್ರಾರ್ಥನಾಂಚ ಕರಿಷ್ಯೆ. ಗಣಪತಿಗೆ ಪ್ರಾರ್ಥನೆ ತುಮಕಶ್ಚೇಕದಂತಶ್ಚಾಕಪಿಲೋ ಗಜಗರ್ಣಿತಃ ಲಂಬೋದರಶ್ಚ ವಿಕಟೋ ವಿಘ್ನರಾಜೋ ಗಣಾಧಿಪಃ ಧೂಮಕೇತುಗಣಾಧ್ಯಕ್ಷೋ ಬಾಲಚಂದ್ರೋ ವಿಧಾನಃ ದ್ವಾದಶೇತಾ ನಾಮಾನಿ ಪಡೆ ಶೃಣುಯಾದಿಭಿ ವಿದ್ಯಾರಂಭೆ ವಾ ಹೇತಾ ಪ್ರವೇಶೆ ನಿರ್ಗಮೇ ತಥಾ ಸಂಗ್ರಾಮೇ ಸರ್ವಕಾರ್ಯೇಷು ವಿಘ್ನಸ್ತಸ್ಯ ನ ಜಾಯತೆ ಅಭೇತಿದಾತಸಿದ್ಧ್ಯರ್ಥಂ ಪೂಜಿತೋ ಅಸುರೈರಪಿ ಸರ್ವವಿಘ್ನೇಶಿತೆ ತಸ್ಮೈ ಗಣಾಧಿಪತಯೇ ನಮಃ. ಏಕದಂತಾಯ ವಿದ್ಮಹೇ ವಕ್ರದುಂಡಾಯ ಧೀಮಹಿ ತನ್ನೋ ದಂತಿ ಪ್ರಚೋದಯಾತ್. ಮಹಾಗಣಪತಿ ಪ್ರಾರ್ಥನಾ ಸಮರ್ಪಯಾಮಿ. आपका कुलदेवता का प्रार्थना करते। शंभवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय शङ्कराय श्रीमन्महादेवाय नमः। कुलदेवताभ्यो नमः। मनसोऽभीष्ट प्रार्थनां समर्पयामि। जातवेदसेतुमवामसोममदाति दुर्गाणि विश्वानावेव सिंहं दविदातिष्ठिः तामग्निवरणां नमसाज्वलन्तें वै रोचनीं कर्मबले सुनिष्ठां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। चामुण्डेश्वरी देवतां प्रार्थनां समर्पयामि। ओम गणानां त्वा गणपतिं हवामहे कविं कवीनापमस्तवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोदभिस्ते रसादनम् अस्मिन् कलशे ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्सुवः महागणपतिदेवताभ्यो आवाहयामि। कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। अस्मिन् कलशे ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्सुवः चामुण्डेश्वरी देवताभ्यो आवाहयामि। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। अस्मिन् कलशे ॐ भूः ॐ भुवः ॐ सुवः ॐ भूर्भुवस्सुवः सोमेश्वर स्वामी देवताभ्यो आवाहयामि।